सष्टं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं लवं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि न च विघ्नभयं तस्य सर्वसिद्धिकरं परं विद्यां धनार्थे लभते धनं पुत्रार्थे लभते पुत्रान् मोक्षार्थे लभते गतिं जपेत गणपतिस्तोत्रं षड्विरमासे परं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः श्रीनारदपुराणे सङ्कटनाशनं नाम गणेशस्तोत्रम्।